सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। वीरदेवः दानशीलः राजा। ज्योतिषे महती श्रद्धा तस्य। प्रतिदिनं सः उषसि उत्थाय दर्पणे मुखं पश्यति, ततः विहाराय उद्यानं गच्छति च। एवं करणात् सौभाग्यं सिद्ध्येत् इति तस्य चिन्तनम्। अथ एकदा सः स्वमुखम् अदृष्ट्वा एव उद्यानं गतः। तत्र कश्चन युवकः दृष्टिगोचरः जातः। तदा राजा अचिन्तयत्, अद्य सर्वादौ मया एतस्य युवकस्य मुखं दृष्टं, न जाने एतस्य किं फलं स्यात् इति। यावत् सः प्रासादं प्रतिगतः तावता नापितः उपस्थितः आसीत् मुखक्षौरकरणाय। मुखक्षौरम् आरब्धम्। तदवसरे क्षौरिकस्य अनवधानस्य कारणतः राज्ञः मुखे व्रणः जातः। एतस्मात् राजा क्रुद्धः जातः। सः नापितं तर्जयित्वा प्रेषितवान्। किञ्चिदनन्तरं तस्य मनसि विचारः आगतः। अद्य प्रातः मया स्वमुखं न दृष्टम्, अपि तु कस्यचन युवकस्य मुखं दृष्टम्। तस्य एव फलम् एतत् इति। अतः सः भटान् सम्प्रेष्य तं युवकम् आनायितवान्। युवकः राजानं प्रणम्य विनयेन अतिष्ठत्। राजा सक्रोधम् अवदत्, अद्य उषसि भवतः एव मुखम् आदौ दृष्टं मया। तस्य परिणामतः मुखक्षौरावसरे व्रणः जातः। सर्वथा दौर्भाग्यकरम् अस्ति भवदीयं मुखम्। तस्मात् भवान् अस्ति दण्ड्यः इति। तदा सः युवकः उक्तवान्, महाराज, यं कमपि दण्डयितुम् अनुग्रहीतुं वा अधिकारः अस्ति एव भवतः। भवतः निर्णयः प्रश्नार्हः न भवति। तस्मात् मां दण्डयितुम् अर्हति एव भवान्। किन्तु ततः पूर्वम् अहं किञ्चित् निवेदयितुम् इच्छामि। अद्य उषसि मयापि आदौ भवतः एव मुखं दृष्टम्। मम मुखस्य दर्शनात् भवता व्रणः प्राप्तः। भवतः मुखस्य दर्शनात् तु मया कठोरं दण्डनं प्राप्यमाणम् अस्ति। इदानीं भवान् एव वदतु, कस्य मुखस्य दौर्भाग्यकरत्वम् अधिकमस्ति इति। एतत् श्रुत्वा राजा क्षणकालं दिग्भ्रान्तः। सः विना वचनं तं युवकं ततः प्रेषितवान्। तस्मात् दिनात् राज्ञी स्थितः अन्धविश्वासः अपगतः।